इयत्ता 9वी व 10वी संस्कृत शिकणाऱ्यांसाठी अत्यंत महत्त्वपूर्ण अपठित पद्यांश. यौवनं धनसंपत्तिः प्रभुत्वम् अविवेकिता एकैकमपि अनर्थाय किमु यत्र चतुष्टयम्. अनर्थाय चत्वारि यौवनं धनसंपत्तिः प्रभुत्वम् अविवेकिता. वयोवृद्धास्तपोवृद्धाः ज्ञानवृद्धाश्च ये परे ते सर्वे धनवृद्धस्य द्वारे तिष्ठन्ति किङ्कराः. धनवृद्धस्य द्वारे तिष्ठन्ति वयोवृद्धाः तपोवृद्धाः ज्ञानवृद्धाः ये परे. येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः ते मर्त्यलोके भुवि भारभूताः मनुष्यरूपेण मृगाश्चरन्ति. ते मृगाः मनुष्यरूपेण चरन्ति येषां विद्या न तपः न ज्ञानं न शीलं न गुणः न धर्मः न. न काष्ठे विद्यते देवो न पाषाणे न मृण्मये भावे हि विद्यते देवस्तस्माद् भावो हि कारणम्. देवः न काष्ठे पाषाणे मृण्मये भावे अस्ति. दरिद्रताधीरतया विराजते कुरूपताशीलतया विराजते उभोजनं च उष्णतया विराजते कुवस्त्रता शुभ्रतया विराजते. केन किं विराजते? धीरतया दरिद्रता शीलतया कुरूपता उष्णतया कुभोजनम आणि शुभ्रतया कुवस्त्रता. उदारस्य तृणं वित्तं शूरस्य मरणं तृणं जिताक्षस्य तृणं लोभो निःस्पृहस्य तृणं जगत्. कस्य किं तृणम्? उदारस्य वित्तं शूरस्य मरणं जिताक्षस्य लोभः निःस्पृहस्य जगत्. आरोग्यं परमो लाभः संतोषः परमं धनं विश्वासः परमं मित्रं राष्ट्रसेवा परं सुखं. परमः लाभः आरोग्यं परमं धनं संतोषः परमं मित्रं विश्वासः परमं सुखं राष्ट्रसेवा. वृथा वृष्टिः समुद्रेषु वृथा तृप्तेषु भोजनं वृथा दानं समर्थस्य वृथा दीपो दिवापि च. कुत्र किं वृथा? समुद्रेषु वृष्टिः तृप्तेषु भोजनं समर्थस्य दानं दिवा दीपः. मक्षिकाः व्रणम् इच्छन्ति धनमिच्छन्ति पार्थिवाः नीचाः कलहमिच्छन्ति वादमिच्छन्ति गर्विताः. के किम् इच्छन्ति? मक्षिकाः व्रणं पार्थिवाः धनं नीचाः कलहं गर्विताः वादम्. तक्षकस्य विषं दन्ते मक्षिकायाश्च मस्तके वृश्चिकस्य विषं पुच्छे सर्वाङ्गे दुर्जनस्य तत्. कस्य कुत्र विषं? तक्षकस्य दन्ते मक्षिकायाः मस्तके वृश्चिकस्य पुच्छे दुर्जनस्य सर्वाङ्गे. व्यसने मित्रपरीक्षा शूरपरीक्षा रणाङ्गणे भवति विनये भृत्यपरीक्षा
दानपरीक्षा च दुर्भिक्षे। परीक्षा व्यसने मित्रस्य, रणांगणे शूरस्य, नये भृत्यस्य, दुर्भिक्षे दानस्य। अल्पाहारी गृहत्यागी, श्वाननिद्रा तथैव च, काकदृष्टिः बकोध्यानं, विद्यार्थी गुणपञ्चकम्। शतेषु जायते शूरः, सहस्रेषु च पण्डितः, वक्ता दशसहस्रेषु, दाता भवति वा न वा। कदा कः जायते, शतेषु शूरः, सहस्रेषु पंडितः, दशसहस्रेषु वक्ता, दाता वा न वा। विद्यार्थी मित्रांनो, श्लोकाचा अर्थ नीट समजून घ्या आणि त्यानंतरच हा प्रश्न सोडवा. जर अर्थ समजला नाही तर 2 वेळा वाचा, 3 वेळा वाचा.